जयशंकर। कथं सन्ति सर्वे? कुशलिनः खलु? How are all of you? All good? Today, without much delay, let us get right into our Sanskrit story. The hero of our story is Manoj. Manoj lives in a big city with his mother, father, and little sister Meena. He has everything that a school-going boy like him could wish for. And yet, he is often complaining about something or the other. Why? What more does he want? What will make Manoj happy? Let us see. मनोजः कारयानेन क्रीडति. आम्, क्रीडति. कीदृशं कारयानं? दूरतः नियन्त्रितं क्रीडनकम्. तस्य कारयानं पुरतः गच्छति, पृष्ठतः आगच्छति, वामतः वर्तयति, दक्षिणतः वर्तयति. यथा मनोजः इच्छति तथा सः कारयानं चालयति. कारयानं गच्छति भित्तिकायाः समीपम्. किन्तु तत् भित्तिकां न आरोहति. तदा एव मनोजस्य जननी तत्र आगच्छति. मनोजः तां वदति, अम्ब, जानाति वा, मम मित्रस्य सूरजस्य समीपम् ईदृशं विमानयानमस्ति. तस्य विमानयानम् उड्डयनं करोति. शोभनमस्ति तस्य विमानयानम्. अम्बा हसति वदति, तव कारयानम् अपि शोभनम् अस्ति मनोज. इति उक्त्वा सा पाकशालां गच्छति. मनोजः नीचैः वदति, अहमपि तादृशं विमानयानम् इच्छामि. अम्बा पाकशालायां व्यस्ता अस्ति. अद्य सा किमपि विशेषं सज्जीकरोति. आम्, अद्य सा पिज़्ज़ा खाद्यं सज्जीकरोति. यदा सर्वं सज्जम् अस्ति तदा सर्वे मिलित्वा अम्बया कृतं पिज़्ज़ा खाद्यं खादन्ति. रुचिकरम् अस्ति. सहसा मनोजः वदति, एकदा डोमिनोस् पिज़्ज़ा आदिष्टव्या. जनकः वदति, केभ्यश्चित् दिनेभ्यः पूर्वम् आनीतं खलु डोमिनोस् तः पिज़्ज़ा खाद्यम्. अद्य अम्बया कृतं पिज़्ज़ा खाद्यं खाद. स्वादिष्टमस्ति. सायंकाले मनोजः द्विचक्रिकां चालयति. मनोजाय स्वस्य रक्तवर्णीया द्विचक्रिका
अतीव रोचते। सः आनन्देन चालयन् अस्ति। तदा मीना आगच्छति। 15 निमेषाः अभवन्। अधुना मम वारः। किन्तु मनोजः द्विचक्रिकाचालनात् न विरमति। मीना उच्चैः आह्वयति, अम्ब पश्यतु, भ्राता मह्यं द्विचक्रिकां न यच्छति। अनिच्छया मनोजः द्विचक्रिकातः अवरोहति, मीनायै द्विचक्रिकां यच्छति च। तदा एव अम्बा आगच्छति, पृच्छति च, किं जातम्? अम्ब, अहं मम स्वकीयां द्विचक्रिकाम् इच्छामि। मनोजस्य अभियाचना। अम्बा वदति, मनोज, वस्तूनां संविभाजनं कर्तव्यम्। तेन अपि सन्तोषः लभ्यते। किन्तु मनोजः, सः तु स्वकीयां भिन्नां द्विचक्रिकाम् एव इच्छति। मनोजस्य स्वकीयं सङ्गणकम् अस्ति। अधुना शालायाः अभ्यासः जालाधारितः खलु? ऑनलाइन स्कूल। शालायाः कृते मनोजस्य सङ्गणकं भिन्नं, मीनायाः सङ्गणकं भिन्नं। किन्तु मीनायाः सङ्गणकं नूतनम्, अतः तत् धृतं कार्यं करोति। मनोजस्य सङ्गणकं किञ्चित् पुरातनम्, अतः सङ्गणकविषये अपि तयोः सर्वदा कलहः भवति एव। अत्र अपि मनोजस्य असन्तोषः। अन्येद्युः पितामहः आगच्छति। पितामहः पितामही च अन्यत्र निवसतः। पितामहं दृष्ट्वा मनोजः मीना च आनन्देन उत्पततः। पितामहः स्यूततः एकं करण्डं निष्कासयति। पितामह्या बर्फीखण्डानि प्रेषितानि। अत्र अपि पुनः मनोजस्य आक्षेपः। बर्फीखण्डानि? अहं पितामहीम् उक्तवान् पाटलगोलकम् इच्छामि इति। मीना आगच्छति। सा पितामहस्य हस्तात् करण्डं स्वीकरोति। मह्यं रोचन्ते बर्फीखण्डानि। मनोजः कोपेन वदति, मह्यं मम अनुजा एव न रोचते इति उक्त्वा सः ततः निर्गच्छति। खिन्नः मनोजः अन्यं प्रकोष्ठं गत्वा एकस्मिन् कोणे उपविशति। मम इच्छानुसारं किमपि न भवति एव। अहं दुःखम् अनुभवामि। तदा मनोजस्य पितामहः आगच्छति, तस्य समीपम् उपविशति च। सः वदति, वत्स मनोज, अद्य शुक्रवासरः। आगामिनि दिनद्वयं
शालायाः विरामः अस्ति खलु? मया सह आगच्छसि किम्? आवयोः गृहे निवासं करोषि वा? मनोजः पृच्छति। मीना अपि आगच्छति वा? न, केवलं त्वां नयामि। मनोजः आनन्दितः भवति। पितामहस्य पितामह्याः च गृहं विशालम्। तत्र निवासः मनोजाय अतीव रोचते। सः झटिति वदति, आगच्छामि पितामह। And so, Manoj goes to stay with his Ajja and Ajji for the weekend. But before I tell you what happens next, you tell me, children, do you think Manoj is wrong? Have you ever had such thoughts? I wish I had what my friend has. Can I not get what I want? Why should I be sharing my things all the time? I love everyone in my family, but when they do not agree with me, I feel like saying, I hate this person. Well, I think this happens with all of us, sometime or the other. And then we feel so miserable and we become cranky. But Ashi Zaltavadi, is there something we can do to feel better? There must be. There has to be. Do you think Ajja and Ajji will have the solution? What will happen when Manoj goes to visit them? Will he know what makes him happy? Thai Matsuna Putkal Zata. Hai ha tumke sangta Mukhavel episode antu. So you have to wait for the next episode to know what happens at Ajja's and Ajji's place. Atta हांव तुमकां थोडे संस्कृत sentences कशे करचे हें शिकयता. I will teach you how to speak about relatives in Sanskrit. All that you have to do is listen carefully and repeat. एषः मनोजः. एषः मनोजस्य जनकः. एषा मनोजस्य जननी. एषः मनोजस्य पितामहः. एषा मनोजस्य पितामही. एषा का? एषा मीना. मीना मनोजस्य अनुजा. मनोजः मीनायाः अग्रजः. Hey, that brings us to the question that was asked in the last episode. What was the question? Anandena saha ka udyanam agacchati. Uttaram asti Anandena saha tasya agraja udyanam agacchati. So, you learnt so many words for relationships today. And if you have listened to the story carefully, you must have also picked a number of Sanskrit names of objects. Let us see how well you followed this story
Here comes today's question. Adyatanaha prashnaha. Eteshu ekam vihaya manojaha sarvam ichchati. Kintat. Manoj wants all of these except one. What is that? I hope you enjoyed learning Sanskrit today and will be looking forward to know what happens when Manoj goes to stay with his grandparents. I'll see you again soon. Lots of love to all of you. Punar Milama. Jai Shankar.